Namaste devotees. This is the most powerful day of Dhanurmasa because today it is Purnima and along with this a very powerful Punarvasu Nakshatra has come today. So I have chanted a very powerful Mahakala Shani Mrityunjaya mantra. This mantra is told by Mother Goddess Parvati. By listening to this powerful mantra today, all sins and sorrows will be destroyed, fears will be removed, and enormous wealth will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Shani Mrityunjayaya Namaha. कालरूपिन् नमस्तेस्तु सर्वपापप्रणाशका नमः कालशरीराय कालनुन्नाय ते नमः। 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 कालरूपिन् नमस्तेस्तु सर्वपापप्रणाशका। नमः कालशरीराय कालनुन्नाय ते नमः। कालरूपिन्नमस्तेऽस्तु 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 सर्वपापप्रणाशका। नमः कालशरीराय कालनुन्नाय ते नमः। कालरूपिन् नमस्तेऽस्तु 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 सर्वपापप्रणाशका। नमः कालशरीराय कालनुन्नाय ते नमः। कालरूपिन्नमस्तेऽस्तु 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 सर्वपापप्रणाशका। नमः कालशरीराय कालनुन्नाय ते नमः। कालरूपिन् नमस्तेऽस्तु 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 सर्वपापप्रणाशका। नमः कालशरीराय कालनुन्नाय ते नमः। कालरूपिन्नमस्तेऽस्तु सर्वपापप्रणाशका। नमः कालशरीराय कालनुन्नाय ते नमः। कालरूपिन्नमस्तेऽस्तु सर्वपापप्रणाशका। नमः कालशरीराय कालनुन्नाय ते नमः।